इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् निर्धनजनेभ्यः सर्वोत्तमोपचार सौविध्यप्रदानं प्रशासनस्य उच्चतमा प्राथमिकता वर्तते। असौ महाराष्ट्र राज्ये नागपुरे विविध विकास परियोजनानाम् उद्घाटनं शिलान्यासं च विहितवान्। प्रधानमन्त्री नरेन्द्र मोदी अद्य आकाशवाणीतः प्रसार्यमाने मन की बात इत्येतस्मिन् कार्यक्रमे वस्त्रापशिष्टानां समाह्वानानि समग्र विश्वाय व्याकुलतायाः एकं बृहत्तमं कारणमिति उक्तवान्। देशे एतेभ्यः समाह्वानेभ्यः निवारणाय अनेकाः प्रशंसनीय प्रयासाः अपि विधीयन्ते इत्यपि प्रशंसितवान्। गृहमन्त्री अमितशाहः अद्य बिहारराज्ये 800 कोटिरूप्यकाणां विभिन्न विकास परियोजनानां लोकार्पणं शिलान्यासं च विहितवान्। छत्तीसगढ़राज्यस्य बीजापुर जनपदे अद्य 50 संख्यकाः माओवादिनः आत्मसमर्पणं कृतवान्। अपि च अद्य सम्पूर्णे हि भारते हिन्दू नववर्षः आमान्यते। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी प्रावोचत् यत् निर्धनजनेभ्यः सर्वोत्तमोपचार सौविध्यप्रदानं प्रशासनस्य उच्चतमा प्राथमिकता वर्तते। असौ प्रोक्तवान् यत् आयुष्मान् भारत योजनायाः अन्तर्गतं कोट्यधिकाः जनाः निःशुल्करूपेण उपचार सौविध्यानि स्वीकुर्वन्ति। श्रीमोदी अद्य महाराष्ट्र राज्ये नागपुरे माधव नेत्रालय प्रीमियर सेंटर इत्येतस्य आधारशिलां संस्थापयन् सूचितवान् यत् जनौषधि केन्द्रेषु निर्धन मध्यमवर्गेभ्यः जनेभ्यः अल्पमूल्येषु एव औषधानि समुपलभ्यन्ते इति। प्रधानमन्त्री प्रोक्तवान् यत् साम्प्रतिकेषु वर्षेषु चिकित्सकीय महाविद्यालयानां एम्स संस्थानां संख्या द्विगुणिता जाता। तत्रैव चिकित्सकीयासनानि त्रिगुणानि जातानि। प्रधानमन्त्री अत्रावधौ निःस्वार्थ सेवायै राष्ट्रिय स्वयं संघ सेवकानां प्रशंसाम् अपि कृतवान्। अथ च तेषाम् अनुशासितापत् साहाय्य प्रयासानां तुलना समराङ्गणे उपस्थितैः सैनिकैः सह कृतवान्। असौ राष्ट्रिय भावनायाः प्रेरणायै आरएसएस संस्थापकाभ्यां डॉ केशव हेडगेवार माधवराव गोलवकर इत्युभाभ्यां श्रेयः प्रदत्तः। एतस्मिन् कार्यक्रमे आरएसएस प्रमुखः मोहन भागवतः, केन्द्रीय मन्त्री नितिन गडकरी, मुख्यमन्त्री देवेन्द्र फडणवीसः च उपस्थिताः आसन्। नागपुरे प्रधानमन्त्री सोलर डिफेन्स एण्ड एरोस्पेस लिमिटेड इत्येतस्मिन् लोइटरिंग म्यूनिशन परीक्षण रेंज इत्येतस्य यूएवी इत्येतस्य च उद्घाटनं कृतवान्। इतः प्राक् दीक्षाभूमिं गत्वा भारतीय संविधानस्य मुख्यशिल्पकाराय बाबासाहेब अम्बेडकराय श्रद्धाञ्जलिम् अपि समर्पितवान्। प्रधानमन्त्री नरेन्द्र मोदी अद्य आकाशवाणीतः प्रसार्यमाने मन की बात इत्येतस्मिन् कार्यक्रमे उक्तवान् यत् वस्त्रापशिष्टानां समाह्वानानि समग्र विश्वाय व्याकुलतायाः एकं बृहत्तमं कारणं विद्यते। असौ प्रावोचत् यत् 1% अल्पानां वस्त्रापशिष्टानां नवीनवस्त्रेषु पुनर्चक्रणं भवन्तीति। अनेनोक्तं यत् भारतं विश्वस्य तृतीयः देशो विद्यते यत्र सर्वाधिकं वस्त्रापशिष्टम् अपसारितं भवति। परञ्च हर्षस्य विषयोऽयं विद्यते यत् अस्माकं देशे एतेभ्यः समाह्वानेभ्यः निवारणाय अनेकाः प्रशंसनीय प्रयासाः अपि विधीयन्ते। हमारे देश में इस चुनौती से निपटने के लिए कई सराहनीय प्रयास किए जा रहे हैं। कई भारतीय स्टार्टअप्स ने टेक्सटाइल रिकवरी फैसिलिटीज पर काम शुरू किया है। वे पुराने कपड़ों और जूते चप्पलों को रिसाइकल कर जरूरतमंदों तक पहुंचाते हैं। कुछ संस्थाएं पुराने कपड़े लेकर उसे दोबारा उपयोग करने लायक बनाती हैं और गरीबों तक पहुंचाती हैं। अत्रावधौ जल संरक्षण विषये प्रवदन् प्रधानमन्त्री सन्तोषं प्रकटितवान् यत् विविधेषु राज्येषु जलसञ्चय सम्बद्धेषु कार्येषु तीव्रता समागतास्ति। श्रीमोदिना अग्रे कथितं यत् अस्मिन्नेव वर्षेऽपि कैच द रेन इत्येतस्मै अभियानाय युद्धस्तरे व्यवस्थाः सम्पादिताः। श्रोतॄन् च समाहूतवान् यत् ते इदम् अभियानं जनान्दोलनत्वेन निर्मातुं कार्यं कुर्वन्तु इति।
जल संरक्षण से ज्यादा लोगों को जोड़ने के लिए जल संचय जन भागीदारी अभियान भी चलाया जा रहा है। प्रयास यही है कि जो प्राकृतिक संसाधन हमें मिले हैं उसे हमें अगली पीढ़ी तक सही सलामत पहुंचाना है। साथियों, बारिश की बूंदों को संरक्षित करके हम बहुत सारा पानी बर्बाद होने से बचा सकते हैं। एतदतिरिच्य विद्यार्थिनः ग्रीष्मकालिकावकाशावधौ रचनात्मकानि कार्याणि कुर्युः इति परामर्शम् अपि प्रदत्तवान्। श्रीमोदिना संघटनानि विद्यालयाः सामाजिकसंस्थाः च संसूचिताः यत् तैः ग्रीष्मकालिकानां क्रियाकलापानाम् आयोजनं करणीयमिति, अपि च स्वकार्यक्रमान् #myholidays इत्यत्र विनिमयं कुर्वन्तु। अपरत्र प्रधानमन्त्रिणा युवभ्यः माई भारत इत्यभिनामधेयकत्वेन दिनदर्शिकात्वेन प्रदर्शितं सूचीगतपटलं चर्चितं यद्धि अस्य वर्षस्य ग्रीष्मकालिकावकाशाय निर्मितमस्तीति। प्रधानमन्त्री साम्प्रतिके एव समये निष्पन्नायां खेलो इंडिया पैरागेम्स क्रीडायां क्रीडालूनां प्रदर्शनं प्रशंसितवान्। अयं कथितवान् यत् एतासु क्रीडासु अस्मिन् वर्षे इतोपि क्रीडालवः भागं स्वीकृतवन्तः। अनेन हि अभिज्ञायते यत् पैराक्रीडाः लोकप्रियाः भवन्तीति। अन्ताराष्ट्रिय योग दिवसस्य अवशिष्टेभ्यः 100 दिवसेभ्यः पूर्वं प्रधानमन्त्री योगचर्यां दैनन्दिन जीवने पालयितुं जनैः आग्रहं कृतवान्। चैत्रनवरात्रेः मङ्गलावसरे जनेभ्यः शुभकामनाः यच्छन् स्वकार्यक्रमम् असौ समापितवान्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। अद्य सम्पूर्णे हि भारते पारम्परिकरीत्या हिन्दू नववर्षः परिपाल्यते। एषः नवसंवत्सरः इत्यपि उच्यते। अस्य आरम्भः चैत्रशुक्लप्रतिपदायाः तिथौ भवति। देशस्य विभिन्नेषु भागेषु विभिन्ननामभिः एषः उत्सवः जनैः आमान्यते। महाराष्ट्रे गोवायां च अयं गुडीपड़वा, आन्ध्रप्रदेशे कर्णाटके च उगादि, कश्मीरे नवरेहः, मणिपुरे साजीवू चेरोबा, असमराज्ये बिहुः, सैन्धव हिन्दुजनाः च चेतीचान्द इत्यभिनामधेयकत्वेन आमान्यन्ते। अस्मिन् अवसरे राष्ट्रपतिः, उपराष्ट्रपतिः, प्रधानमन्त्री च जनेभ्यः शुभकामनाः प्रदत्तवन्तः। गृहमन्त्री अमितशाहः अद्य बिहारराज्ये 800 कोट्यधिकरूप्यकाणां विभिन्नानां विकासात्मक परियोजनानां लोकार्पणं शिलान्यासं च विहितवान्। पटनायां राज्यस्तरीय सहकारिता सम्मेलनस्य उद्घाटनावसरे श्रीशाहः स्वतन्त्रतायाः 75 वर्षाणाम् अनन्तरं सहकारिताक्षेत्रस्य कृते एकस्य मन्त्रालयस्य संघटनाय प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अपि प्रशंसितवान्। छत्तीसगढ़ राज्यस्य बीजापुर जनपदे अद्य 50 संख्यकाः माओवादिनः आत्मसमर्पणं कृतवन्तः। येषु 13 माओवादीषु 68 लक्षरूप्यकाणां पुरस्कारराशिः समुद्घोषितः आसीत्। राज्ये एतस्मिन् बृहत्तमं सामूहिकात्मसमर्पणम् अस्तीति सूच्यते। म्यांमारदेशस्य माण्डले क्षेत्रस्य निकटवर्तीनि क्षेत्रे 5.1 परिमितात्मकः भूकम्पः समागतः। यूएस भौगोलिक सर्वेक्षणानुसारं शुक्रवासरे भूकम्पस्य तीव्रता 7.7 परिमापकी परिलक्षिता आसीत्। अस्मिन् भूकम्पे मृतकानां संख्या 17 संख्यकाः जाताः। सममेव मार्गाः, भवनानि, सञ्चारसाधनानि क्षतिग्रस्तानि जातानि। अनेन भूकम्पेन माण्डले क्षेत्रस्य विमानपत्तनस्थानकमपि दुष्प्रभावितं, येन साहाय्योद्धारकार्ये सारल्यं न सम्भवति। आईपीएल इति क्रीडा मालिकायां सनराइजर्स हैदराबाद दिल्ली कैपिटल्स दलयोर्मध्ये स्पर्धा विशाखापत्तनम क्रीडाङ्गणे प्रचलति। प्रथमं क्रीडयता सनराइजर्स हैदराबाद दलेन 63 धावनाङ्काः विनिर्मिताः। इति वार्ताः।